दशकं 76 मन्दक्रान्ता छन्दस् गत्वा सान्दीपनिम् अथ चतुष्षष्टिमात्रैरहोभिः सर्वज्ञस्त्वं सह मुसलिना सर्वविद्यां गृहीत्वा पुत्रं नष्टं यमनिलयनाद् आहृतं दक्षिणार्थं दत्त्वा तस्मै निजपुरमघानादयन् पाञ्चजन्यं स्मृत्वा पशुपसुदृशः प्रेमभारः प्रणुन्नाः कारुण्येन त्वमपि विवशः प्राहिणोरुद्धवं तं किञ्चामुष्मै परमसुहृदे भक्तवर्गाय तासां भक्त्युद्रेकं सकलभुवने दुर्लभं दर्शयिष्यन् त्वन्माहात्म्यप्रतिमपिशुनं गोकुलं प्राप्य सायं त्वद्वार्ताभिर्बहुसरमयामासनन्दं यशोदां प्रातर्दृष्ट्वा मणिमयरथं शङ्किताः पङ्कजाक्ष्यः श्रुत्वा प्राप्तं भवदनुचरं त्यक्तकार्याः समीयुः दृष्ट्वा चैनं त्वदुपमलसद् वेशभूषाभिरामं स्मृत्वा तव विलसितानि उच्चकैस्तानि रुद्धालापाः कथमपि पुनर्गद्गदां वाचमूचुः सौजन्यादीन्निजपरभिधामप्यलं विस्मरन्त्यः श्रीमन् किं त्वं पितृजनकृते प्रेषितो निर्दयेन क्वासौ कान्तो नगरसुदृशां हा हरे नाथपायाः आश्लेषाणाम् अमृतवपुषो हन्तते चुम्बनानाम् उन्मादानां कुहकवचसां विस्मरेत् कान्तकाः वा रासक्रीडालुलितललितं विश्लतस्केशपाशं मन्दोद्भिन्न श्रमजलकणं लोभनीयं त्वदङ्गं कारुण्याब्धे सुकृदपि लिङ्गितुं दर्शयेति प्रेमोन्मादाद्भुवनमदन त्वत्प्रियास्त्वां विलेपुः एवं प्रायैर्विवशवचनैराकुला गोपिकास्ताः त्वत्सन्देशैः प्रकृतिमनयत् सोऽथ विज्ञानगर्भैः भूयस्ताभिर्मुदितमतिभिः त्वन्मयीभिर्वधूभिः तद्वार्ता सरसमनयत् कानिचेद्वासराणि त्वत्प्रोद्गानैः सहितमनिशं सर्वतो गेहकृत्यं त्वद्वार्तैव प्रसरति मितः सैव चोत्स्वापलापाः चेष्टाप्रायस्त्वदनुकृतयः त्वन्मयं सर्वमेवं दृष्ट्वा तत्र व्यमुहदधिकं विस्मयाद् उद्धवोऽयं राधाया मे प्रियतममिदं मत्प्रियैवं ब्रवीति त्वं किं मौनं कलयसि सखे मानिनी मत्प्रियेव इत्याद्येव प्रवदति सखी त्वत्प्रियो निर्जने माम् इत्थं बाधैररमयदयं त्वत्प्रियाम् उत्पलाक्षीम् येषामिद्राक् अनुपगमनं केवलं कार्यभारात् विश्लेषेऽपि स्मरणदृढता सम्भवान् मास्तु खेदः ब्रह्मानन्दे मिलति न चिरात् सङ्गमो वा वियोगः तुल्यो वस्यात् इति तव गिरा सोकरोन्निर्व्यथास्ताः एवं भक्ते सकलभुवने नेक्षिता न श्रुता वा
किं शास्त्रौघैः किमिह तपसा गोपिकाभ्यो नमोऽस्तु इत्यानन्दाकुलमुपगतं गोकुलाद् उद्धवं तं दृष्ट्वा हृष्टो गुरुपुरपते पाहि माम् आमयोगात्।